यात्रा यज्ञा व्रता धर्मा दानान्यन्यान्यसंख्यया तव नाम स्मृतेर्भक्त्या कलां नार्हन्ति षोडशीम्। अहो भाग्यमहो भाग्यं विष्णुनामानुवर्तिनां तेषां दूरो याम्यलोकः स्वर्गो मोक्षश्च तत्फलम्। माहात्म्यं विष्णुनाम्नो हि वर्णितुं केन शक्यते। अजामिळो मृत्युपाशात् मुक्तो वैकुण्ठगो यतः। अयमेव महाधर्मो नराणां तारकस्मृतः। विष्णौ सदा भक्तियोगः तन्नाम ग्रहणादिभिः। नैको जामिळ एव पापजलधिं सन्तीर्णवान्नामतः। प्रह्लादोऽपि गजेन्द्रपूर्वबहवो दुःखाम्बुधेस्तारिताः। यन्नामस्मरणामृताम्बुधिनिमग्नोऽद्यापि गौरीपतिः। यद्याने निरताः प्रजापतिमुखाः प्राप्ता महावैभवम्। यन्नाम ते सर्वजगद्दुरन्तदुष्कर्मशैलांश्च बहून् भिनत्ति। स सर्वशक्ते स हि विश्वरूप प्रसीद मामनिरुक्तात्मशक्ते। अनुग्रहार्थं भजतां पदाब्जम् अनामरूपस्त्वगुणो ह्यजन्म। नामानि रूपाणि गुणान् क्रियाश्च जन्मानि गृह्णासि समां प्रसीद। जन्मादिभिर्जने मोहानुग्रहावधिकारतः करोषि साम्प्रतं भूयोऽनुग्रहस्तु भवेन्मयि। दयापाङ्गलवो भूयादिहामुत्रेष्टवर्षणः। अन्यथा नात्र सन्देह इति चित्ते सुनिश्चितम्। ॐ नमो वेङ्कटेशाय पुरुषाय महात्मने महानुभावाय महामायिने मेयकर्मणे। नाम्नैव भाव्यं खलु सर्वरक्षणं मायाविनो विश्वकुटुम्बिनस्ते। स्थलेषु दुर्गेषु जलेषु खेषु गर्भेष्वरण्येषु च कैतवेषु। महाविपत्सु त्वन्नाम स्मरणे तद्विनाशनं। बहुसम्पत्सु ते नाम विस्मृतौ तद्विनाशनं। तस्मात् त्वन्नाम सक्तोऽहं सर्वदा त्वदनुग्रहात्। त्वत्प्रेरितस्त्वदीयत्वात् मत्पुण्यं त्वद्दयाबलात्। न कदाचिद्भयं मेऽस्ति दिव्यनामरतो यतः। तथापि ते कृपापाङ्गा लेशलेशोऽस्तु मय्यहो। श्रीशचित्रं चरित्रं ते न जाने बहुदुष्कृतिः। सर्वज्ञमेकदा किं वा वदे त्वां कृपया वमां। नाम्ना महाघौघहानिः तेन देहः हृदो शुचिः। तं दृष्ट्वा प्रीयसे विष्णो ततः सत्कर्मसङ्ग्रहः। कर्मणा ज्ञानसिद्धिश्च तेन प्रीतिस्तवाद्भुता। अपरोक्षमगर्भश्च मुक्तिरानन्दवर्धनं। गोदानकन्यादानादि पृथिवीरेणुसङ्ख्यया। दुर्भिक्षे जाह्नवीतीरे प्रत्यहं कोटिभोजनं। त्वन्नामस्मरणे तुल्यं नाम माहात्म्यमीदृशं। तस्मान्नाम स्मृतिः शुद्धा सुलभा पुरुषार्थदा। लोकोत्तरस्त्वयं मार्गः प्रजानाम कुतो भयः। यत्र भक्तिवशाद्विष्णोः नाम स्मृतिपरायणाः। येनैकदा विष्णुपदाब्जयुग्मे समर्पितं चित्तमनन्यबुद्ध्या। यमोऽपि तद्दूतगणाः सपाशाः पश्यन्त्यघौघाश्रयमप्यहो नहि। इति चतुर्थोऽध्यायः। अथ देवशर्माणां प्रति। स्तुतिप्रसन्न श्रीनिवासकृत वरप्रदानादिवर्णनम्। देवशर्मोवाच सर्वलोकजननी कमलाया देशकालविततारमणीते सातिमृद्वतसिका कुसुमाभोत्सङ्गगापि तव हृत्कमलस्था ब्रह्मशङ्करपदार्पणदक्षा सर्वलोकशुभदाद्रवचित्ता यत्कटाक्षलवमात्रपदस्थाः प्रार्थयन्त्यज शिवेन्द्रमुखाहि भारती प्रमुखसुन्दरयोषिद्गणमतीतबहुसुन्दररूपां आलिलिङ्गसि चतुष्करपद्मैः मन्दहासवदनां सरसार्धं नित्यमुक्ता दोषदूरा त्वदूनाधिकसद्गुणा त्वत्पादपूजने नित्यं बद्धकङ्कणभूषिता अभीष्टदाने भक्तानां कल्पवृक्षायिता रमा चिन्तामणिकामधेनु करुणासागरायिता लक्ष्मीः पुरस्तात् पश्चाच्च दक्षिणोत्तरतश्च या ऊर्ध्वाधरादिभागस्था जगत्सृजति पातिः गुणैस्तथा प्रसवितृवरणीयगुणोर्जिता प्रकाशमतिमूर्तिश्च ध्येया बुद्धिप्रचोदिका दुरन्नाद्दुर्ग्रहत्वाच्च सातकादुपपातकात् स्वगायकत्राणदक्षा गायत्रीत्युदिता रमा सवितुर्द्योतकत्वाच्च भक्तेष्टप्रसवे रता चराचरप्रसविता सावित्री कमला स्मृता वागीशत्वात्वचोदानात् कीर्तिता च सरस्वती कान्तिरत्यादिदानात् सा भारतीत्यादिनामिका गुणपूर्णत्वयोगेन ब्रह्मवशे स्थिता ब्रह्माण्डान्तर्बहिर्व्याप्ता स्थूला सूक्ष्मा च मध्यमा कर्मणां गुणरूपाणां सर्वेषां च नियामिका यद्दयापाङ्गलेशेन त्वैहिकी हि सर्वसम्पदः स्वर्विरक्तीश सद्भक्ति ज्ञप्तिमुक्तिर्व्रजन्ति लोकातीता लोकपूज्या तवात्यन्तप्रिया मता सर्वशक्ता सर्वसुखा सर्वलक्षणसंयुता अनेकगुणसम्पूर्णा पूर्णकामा च सर्वदा अप्रमेयप्रमेयापि समस्तपुरुषार्थदा महदैश्वर्यसौभाग्य तथापि त्वानुवर्तिनी स्मरति ध्यायति स्तौति नमत्यर्चति पश्यति तपति त्वां जपति च सेवते त्वां प्रतीक्षते नित्या वियोगिनी नम्रा सम्प्रार्थयति सर्वदा किमुतान्येऽल्पजीवाश्च मादृशा वृत्तिवर्जिताः दरिद्रा बन्धुरहिता अनाथा जीवनार्थिनः तेषां त्वत्प्रार्थनाकाङ्क्षा नाश्चर्यं भुवनत्रये श्रीवेङ्कटेशमत्स्वामिन् ज्ञानानन्ददयानिधे शरणागतसन्त्राणा वरणाभीष्टवर्षणा श्रीशते रूपकर्माणि ब्रह्मरुद्राहिपादिभिः अगण्यानि ह्यवेद्यानि ह्यचिन्त्यात्यद्भुतानि च एवं पूर्णे त्वन्महिम्नि नाहं शक्तोऽस्मि वर्णने कश्चाहं का च मे शक्तिः किमिति स्तौमि मन्दधीः अलसोऽहमहङ्कारी चाज्ञो मूर्खः शठः खलः ज्ञानभक्त्यादिहीनश्च कामक्रोधादिपूरितः मनोजयादिहीनश्च सदा विषयलम्पटः पांसूनां वृष्टिबिन्दूनां मद्दोषाणां मितिर्नहि गुणास्त्वयि यथा पूर्णाः दोषाः पूर्णास्तथा मयि अलसत्वादहङ्कारात्। अज्ञानाल्लोभतो मया। दम्भात् प्रमादात् दाक्षिण्यात् स्वभावात् सङ्गतः कृतान्। अपारानपराधान् मे ह्यगणेयान् क्षमस्व माम्। पिता माता गुरुर्भ्राता सखा बन्धुस्त्वमेव मे। विद्या सत्कर्म वित्तञ्च पुरः पृष्ठे च पार्श्वयोः। मूर्ध्नि हृत्कमले मेऽन्तर्बहिर्जन्मनि जन्मनि। कुलस्वामीष्टदेवो नो वृतः पितृपितामहैः। सर्वं त्वमेव लक्ष्मीश न जाने त्वां विना परम्। दुस्मृतिं हर दूरान्मे विस्मृतिं ते विलोपय। त्वत्स्मृतिं सम्प्रदेह्यद्य त्वत्समो नास्ति मे प्रियः। त्वन्मनास्त्वद्गतप्राणः त्वत्पादाम्बुजसंश्रितः। तव भक्तोऽस्मि दासोऽस्मि शिष्यः पुत्रोऽस्मि केवलम्। भर्ता त्वमेव विश्वस्य स्मरामि त्वामहर्निशम्। श्रीहरिर्मम हृत्पद्मा कर्णिकास्थोऽति सुन्दरः। पद्मासनसमासीना इन्द्रनीलसमद्युतिः। कञ्जकोमलपादाब्जः कुङ्कुमाधिकवर्णवान्। वज्राङ्कुशध्वजाब्जाङ्का पादाब्जनखरक्तवान्। क्वणन्नूपुरसन्नाद वलयाढ्यपदाम्बुजः। अतसी पुष्पसङ्काश तेजः पुञ्जोरुरञ्जितः। नितम्बे पीतवसनस्वर्णकाञ्च्यं चितोच्युतः। विरिञ्चाधारसौवर्ण गम्भीराब्जाभनाभिकः। ब्रह्माण्डगूहकमृदुश्लक्ष्णरेखात्रयोदरः। धर्मस्तनो धर्मपृष्ठः श्लक्ष्णसूक्ष्मतनूरुहः। श्रीवत्साङ्कः कौस्तुभादि वैजयन्ती हृदम्बुजः। उन्नतांसो जानुलम्बी बाह्वभीतिवरप्रदः। कुङ्कुमाङ्के करतले शङ्खचक्रसुलक्षणः। किङ्किणीकङ्कणलसद्वलयाङ्गदभूषितः। कम्बुग्रीवः सुबिम्बोष्ठः कुन्दकुड्मलदन्तवान्। आदर्शवदृश्यसूक्ष्म गण्डयुग्मसुमण्डितः। सुनासो निमिषः सुभ्रूः करुणापूर्णलोचनः। शरत्पूर्णेन्दुवदनो नतनीलसुकुन्तलः। अतुल्यतिलकोपेतो रत्नकुण्डलमण्डितः। स्फुरद्रत्नकिरीटी च सर्वलक्षणसंयुतः। जगद्विलक्षणः श्रीमान् मद्बिम्बो नित्यचित्सुखः। सूर्यकोटिप्रतीकाशः चन्द्रकोटिसुशीतलः। अनन्तवेदैर्ब्रह्माद्यैः अवेद्यो प्राकृतो हरिः। श्रीधराभ्यां समाश्लिष्टो ब्रह्मरुद्रेन्द्रसेवितः। पूर्णानन्दज्ञानदया मूर्तिः परममङ्गलः। मङ्गलाङ्गो मङ्गलाङ्को भक्तमङ्गलदायकः। करुणामृतपूर्णाभ्यां लोचनाभ्यां समीक्षते। काचिन्ताम इहामुत्र सर्वारिष्टं हरत्यसौ। त्वत्पादाम्बुजविश्वासः सर्वाभीष्टं ददातिः। इति स्मरन्नहोरात्रं त्वामहं शरणं गतः। भो स्वामिन् पूर्णकामस्त्वं सम्पूर्णैश्वर्यवानपि। स्वप्रयोजनहीनोऽपि मायया बहुरूपवान्। लोकोपकरणायैव त्वितराः साध्यकृत्यवान्। बह्वद्रिधारणं सेतोरनायासेन कल्पनम्। ब्रह्माण्डमद्भुतं स्थूलं क्षणेनोत्पादितं त्वया। वहसि त्वमुपायेन बहुसूक्ष्ममृदूदरे। एवं महाभारवहस्य विश्वकुटुम्बिनः करुणापूर्णसिन्धोः मम त्वदीयस्य सुसूक्ष्मलेश लवात्मकस्योद्धरणं कियत्ते। श्रीवेङ्कटेशमत्स्वामिन् ज्ञानानन्ददयानिधे दुःखसागरमग्नं मां स्वीयं नोद्धरसे कुतः। श्रीनिवासकृपापूर्णा भक्तपोषणदीक्षिता संसारारण्यपतितं दयया नेक्षसे कुतः। भक्तबन्धो दयासिन्धो त्वत्पादाब्जे नमाम्यहम्। सूक्तासूक्तमिदं सर्वमपराधं क्षमस्व मे। वरं वरद मे देहि भक्तिं त्वत्पादयोः स्मृतिं। सदा नामार्थविज्ञानं देहीहामुत्र सौख्यदम्। श्रीस्वामितीर्थदुग्धाब्धौ श्वेतद्वीपे सुमण्डपे श्रीभूभ्यां विहरन् विष्णो मुक्तिं भक्ताय देहि मे। श्रीसूत उवाच। इत्थं स्तुत्वा वेङ्कटेशं रमेशं तूष्णीं भूतो देवशर्मा सुभक्तः। भक्तेभ्योऽभीष्टार्थवर्षप्रबुद्धं साष्टाङ्गं तं प्राणमत्स्वेष्टदेवम्। अथ स्तोत्रेण सन्तुष्टः श्रीनिवासः सतां गतिः। मेघगम्भीरया वाचा वरदानमथाब्रवीत्। श्रीभगवानुवाच। प्रीतोऽहं ते द्विजश्रेष्ठा मदुपासनकर्मणा महदैश्वर्यसंसिद्धिकारणं स्तोत्रमुत्तमम्। कृतवानसि तस्मात् त्वं मा भैष्टात्र परत्र हि मत्प्रियप्राणशिष्यस्य गुरुपादावलम्बिनः। विपन्नाशः सम्पदाप्तिः भूयात्ते मदनुग्रहात्। मम भक्तस्य ते गेहे स्वर्णवृष्टिर्दिने दिने। अयुतायुश्च ते दत्तं पुत्रपौत्रास्त्वदायुषः। शतपूरुषपर्यन्तं भुक्त्वा भोगाननेकशः। ततो मत्पदमाप्नोषीत्युक्त्वा तूष्णीं बभूवः। श्रीसूत उवाच। भोः शौनकाद्या मुनयो निस्सङ्गाश्च तपस्विनः। भक्तवश्यो वेङ्कटेशः प्रसन्नो भवति ध्रुवम्। यूयं गत्वा वेङ्कटेशं रमेशं नत्वा स्तुत्वा वेदवेद्यं सुभक्त्या। भक्तेभ्योऽभीष्टार्थवर्षप्रबुद्धं सम्प्रीणीध्वं तेन वोऽभीष्टसिद्धिः। श्रीवेङ्कटेशस्य कथामृतं त्विदं माहात्म्यसारं सुतपस्विगम्यं। श्रीवेङ्कटेशस्य महाप्रियप्रियं लोकोत्तरं देवऋषिप्रियं च। समस्तपापौघविनाशकारणं समस्तपुण्यौघसमृद्धिकारणं। श्रीवेङ्कटेशस्य पदारविन्दयोः सद्भक्तिवृद्धावसमानकारणं। वक्तुः श्रोतुः पाठकस्य पारायणपरस्य च परात्परो वेङ्कटेशः प्रसन्नो भवति क्षणात्। स्तोत्रेणैव हि सन्तुष्टो वेङ्कटेशो रमापतिः। यान् यान् कामान् कामयन्ते तांस्तान् मुक्तिं ददाति च। इति पञ्चमोऽध्यायः। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीवेङ्कटाद्रिनिलयः कमलाकामुकः पुमान् अभङ्गुरविभूतिर्नस्तरङ्गयतु मङ्गलम्। श्रीकृष्णार्पणमस्तु।